ॐ अथ श्रीभूसूक्तम्। ॐ भूमिर्भुम्नाद्योर्वरेणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्नाद्याय दधे आयङ्गौः पृश्निरक्रमे दशनन्मातरं पुनः पितरं च प्रयन्त्सुवः त्रिगुंशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यं तश्चरति रोचन व्यख्यन्महिषः सुवः यत्त्वा क्रुद्धः परो वपमन्युना यदवर्त्य सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासुकी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीद समुद्रवती सावित्री आनो देवी मह्यङ्की महोधरणी महोध्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिनी सरसिज इह वायुमती जलशयनी श्रियं धाराजा सत्यं तोपरिमेदिनी सोपरिधत्तं गाय विष्णुपत्नी महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् ॐ धनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात् शृण्वन्तः श्रोणाममृतस्य गोपां पुण्यामस्या उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनागं हविषा यजामः त्रेधा विष्णुरुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणयति श्रव इच्छमाना पुण्यग्श्लोकं यजमानाय कृण्वति स्योना पृथिवी भवानृक्षरानिवेशनी यच्चानः शर्म सप्रथाः अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां माता मेदिनी महता महेशा सावित्री गायत्री जगत्युर्वे पृथ्वी बहुला विश्वा
भूता कतमाकाया सा सत्येत्यमृतेति वसिष्ठः सक्तुमिवति त उना पुनन्तो यत्र धीरा मनसा वाचमक्रता अत्र सखाय सख्या निजानते भद्रेषां लक्ष्मीर्निहिताधिवाची ॐ शान्तिः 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 इति श्रीभूसूक्तं हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ